वाक्ये एव वर्तते। अन्ततो गत्वा वाक्यस्फोटो अतिनिष्कर्षे तिष्ठति इति मतस्थितिः। वैयाकरणानां सिद्धान्तः वाक्यस्फोटे एव मुख्यं वाचकत्वं तस्यैव अर्थप्रत्यायकत्वं वर्तते मुख्यं। किन्तु वाक्यस्फोटः निरवयवः अस्ति, तस्य ज्ञानं कथं भवितुमर्हति? एवं न भवितुमर्हति। सामान्यतः तत्र पदानि न सन्ति, अतः किं क्रियते? तस्यैव ज्ञानार्थं पदानि कल्प्यन्ते। वाक्यस्फोटे एव मुख्यम् अर्थवत्वं वर्तते। अवगम्यते वा? वाक्येनैव लोके अर्थस्य प्रतीतिः जायते। क्यों मुख्यं? किमर्थं? लोके अर्थप्रतीतिजनकत्वं तस्यैव अस्ति, अतएव मुख्यत्वं तस्य। वाक्येनैव लोके अर्थप्रतीतिः जायते। प्रयोज्य प्रयोजक वृद्ध व्यवहारेण वाक्ये एव शक्तिग्रहः प्रथमतः भवति। वाक्येनैव अर्थस्य प्रतीतिः भवति। लोके वाक्यस्यैव प्रयोगः क्रियते। घटः इति केवलम् उच्यते वा? घटः इति केवलम् उच्यते चेत् कः बोधः भवेत्? घटः जातः, भविष्यति, नष्टः। निराकांक्ष प्रतिपत्तिः वाक्यं विना न भवति। भवति वा? निराकांक्ष प्रतिपत्तिस्तु वाक्य प्रयोगे कृते सत्येव भवति। तर्हि वाक्यस्यैव मुख्यत्वमस्ति। अर्थप्रत्याय मुख्यं यत् अर्थप्रत्यायकत्वं निराकांक्ष प्रतिपत्तिजनकत्वं तद् वाक्ये एव वर्तते। तस्यैव वाक्यस्य मुख्यम् अर्थवत्वम्। अवगतं वा? तर्हि तत्र वाक्ये, वाक्यं नाम वाक्यस्फोटः या वर्तते, वैखरी वाक्यमिति न। तत्र वाक्ये वर्णाः अथवा पदानि किमपि न सन्ति, अवयवः नास्ति। तर्हि कथं तस्य वाक्यस्य ज्ञानं भवेत्? कथं तस्य साधुत्वं शास्त्रेण प्रतिपाद्येत? यत्र तु अवयवः नास्ति, निरवयवः खलु। निरवयवश्चेत् कथं तत्र शास्त्रस्य प्रवृत्तिः भवितुमर्हति वा? न प्रकृतिः अस्ति, न प्रत्ययः अस्ति, किमपि नास्ति। अस्माकं ज्ञानं कथं भविष्यति? तस्य ज्ञानं, वाक्यस्फोटस्य ज्ञानं कथं भवितुमर्हति? अतः शास्त्रकारैः करुणावद्भिः अस्माकं समेषां तद् ज्ञानार्थं काचित् प्रक्रिया आश्रिता। प्रक्रिया का आश्रिता? तत्र पदानि कल्पितानि, पदानां कल्पना कृता, पदेषु अपि प्रकृतिप्रत्यय विभागस्य कल्पना कृता। एवं रीत्या सर्वं कल्पयित्वा अस्मिन् अर्थे अयं प्रत्ययः, अस्मिन् अर्थे अयं शब्दः साधुः, एवं रीत्या कल्पितानां साधुत्वं बोधितं पदानां। किन्तु कल्पितानां पदानां साधुत्वे बोधिते सति पदानां विशिष्टानाम् इत्युक्ते प्रकृतिविशिष्टानाम् अथवा प्रत्ययविशिष्टानां पदानां साधुत्वं बोधितं। किन्तु तेषां साधुत्वज्ञाने वस्तुतः तात्पर्यं तेषां नास्ति। पदसाधुत्वज्ञानद्वारा वाक्यस्यैव साधुत्वे तत्र साधुत्वज्ञाने तात्पर्यं महर्षिणां वर्तते। अवगतं वा? तत्र अन्यः उपायः नास्ति। अयम् उपायः एव आश्रयणीयः। यतो हि निरवयवः सः, यथा ब्रह्म भवति वेदान्तिनां। तत्र ब्रह्म किम् अस्ति? तत्र निरवयवम् अस्ति। अस्माकं बुद्धिः तत्र ब्रह्मणि स्थापनीया चेत् कथं स्थापयितुं शक्यते? कश्चन पदार्थः भवति, घटः पटश्चेत् अस्माकं बुद्धिः काचित् आकृतिः भवति, आकारः भवति, प्रकारः भवति चेत्
बुद्ध्या आलोचयितुं शक्यते, किन्तु यद् निरवयवं तत्र साक्षात् बुद्धि अवतारणीया चेत् न अवतारयितुं शक्यते। अतः किं क्रियते, पूर्वम् कल्पितं किञ्चित् रूपं स्वीकृत्य परमेश्वरस्य चतुर् हस्तः विष्णुः भवति, सशङ्खचक्रम् इत्यादि रूपेण किमपि भगवत्याः शिवस्य वा कस्यचित् किञ्चित् कल्पनां कृत्वा रूपस्य तत्र बुद्धेः अवतरणं सम्भवति। हस्तः अस्ति, त्रिशूल अस्ति, एतत् सर्वं वर्तते, तत्र अस्माकं बुद्धेः अवतरणं सम्भवति। तद् अवतार्य तत्र बुद्धिम् अवतार्य अनन्तरं तत्र मिथ्यात्वं ज्ञायते अस्माभिः। तत्र क्रमः अस्ति, तेन क्रमेण पुनः निरवयवे बुद्धेः अवतरणम् अस्माकं भवति। एवं रीत्यैव भवितुम् अर्हति, अन्यः उपायः नास्ति। तावतैव इष्टसिद्धे आरोपितं तत् सत्यं, तावतैव इष्टसिद्धे तावतैव अस्माकम् इष्टं सिद्ध्यति। अग्रे प्रकृति प्रत्यय विभागः तत्तदर्थ विभागश्च सर्वः कल्पित एव। परमार्थतस्तु स्फोट एव अर्थवान् इति सिद्धान्तात्। प्रकृति प्रत्यय विभागोऽपि कल्पितः, तत्तदर्थ विभागः, अस्याः प्रकृतेः अयमर्थः, अस्य प्रत्ययस्य अयमर्थः इति यः अर्थ विभागः वर्तते सोऽपि कल्पितः। परमार्थतस्तु वस्तुतस्तु स्फोट एव अर्थवान् इति सिद्धान्तात्। तर्हि सारांशरूपेण एवमेव त्वस्ति यत् अधातु अत्र पर्युदासग्रहणात् अर्थवत्वस्य लाभः भवितुम् अर्हति। कल्पितार्थवत्वमादायैव अर्थवत्ता अस्माभिरपि व्यवह्रियते। तत्र इन् अध्ययन इत्यत्र कल्पितमर्थवत्वमस्ति, कल्पितं क्रियावाचकत्वमस्ति, तावतैव तस्य अर्थवत्वम् अस्ति। प्रत्ययविषयेपि तथैव अस्ति भो, तत्रापि कल्पितम् अर्थवत्वं, कल्पितमेव अर्थवत्वं स्वीक्रियते। प्रत्यय इति महासंज्ञा अस्ति, महासंज्ञाकरणम् अन्वर्थत्वलाभार्थं भवति। तर्हि कन् इत्यस्य प्रत्यय इति संज्ञा अस्ति खलु, तर्हि तस्य अर्थवत्वं वक्तव्यं। तद् अर्थवत्वं वास्तवं नास्ति, तत्र आरोपितम् अर्थवत्वम्, आरोपितं सर्वत्र आरोपितं। प्रकृति प्रत्यय विभागः तत्तदर्थ विभागः सर्वः कल्पितः एव, सर्वः आरोपितः, कल्पितः इत्युक्ते आरोपितः। परमार्थतस्तु स्फोट एव अर्थवान् उक्तं च हरिणा परमार्थतः वस्तुतः उक्तं च हरिणा उपायः शिक्षमाणानां बालानाम् उपलालनाः असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते इति उक्तम्। हरिणा भर्तृहरिभिः किमुक्तम्? उपायाः शिक्षमाणानाम् इति क्वचित् पाठः, शिष्यमाणानाम् इत्यपि क्वचित् पाठः। शिष्यमाणानां छात्राणां बालानाम् अथवा शिक्षमाणानां बालानां समानमेव। शिक्षमाणानां बालानां शिक्षणम् अध्ययनं कुर्वतां बालानां उपायाः ये भवन्ति, उपायाः उपलालनाः भवन्ति। उपलालनाः इत्युक्ते वञ्चनास्थानापन्नाः मिथ्याभूताः सर्वे उपायाः। अस्माकं यद् बालः यः भवति तस्य कृते यदा अस्माभिः पाठ्यते तर्हि क से कबूतर इति पाठ्यते, ख से खरगोश इति पाठ्यते, ए से ए फॉर एप्पल, बी फॉर बॉल इति पाठ्यते खलु। किं भवति वा तथा? क से कबूतर भवति, क इत्यस्य कबूतर इति अर्थः अस्ति, ख इत्यस्य खरगोश इति, किन्तु पाठ्यते तथैव।
तर्हि अयम् उपायः अस्ति, अयं वञ्चना एव वर्तते, मिथ्याभूतम् एव इदं सर्वं। क से कबूतर न भवति, किन्तु अस्माकं तात्पर्यं कुत्र अस्ति? तद्व्याजेन सह क ख ग घ एतेषां वर्णानां ज्ञानं तस्य स्यात्। सत्यस्य ज्ञानं ज्ञानार्थम् असत्ये वर्त्मनि असत्यं मार्गम् आश्रित्य सत्यस्य ज्ञानं कार्यते। तद्वत् अत्र सर्वम् असत्यं, प्रकृतिः, प्रकृतिप्रत्यय विभागः, तत्तदर्थ विभागः, एतत् सर्वम् असत्यम्। अस्मिन् असत्ये मार्गे स्थित्वा अनन्तरम् एतत् सर्वं मिथ्याभूतमस्ति इति ज्ञात्वा सत्यं यदस्ति तत् ज्ञातुं शक्यते। इत्युक्ते आरोपिते न, अन्यथा साक्षात् सत्यम् इत्युक्ते कीदृशमस्ति? निरवयवमस्ति, अखण्डमस्ति। तत्सर्वं कथं बोधयितुं शक्यते वा? नैव शक्यते। तत्र बुद्धेः अवतरणमेव न भवितुमर्हति। बालानां विशिष्य महर्षीणां ऋषीणां तादृशां प्रज्ञावतां योगिनां विषये नास्ति। बालानां तु बुद्धेः अवतरणं तथा भवितुं नार्हति। अतः सर्वं पूर्वम् असत्यं सर्वम् उक्त्वा क से कबूतर ख से खरगोश एवं रीत्या अयम् इयं प्रकृति अयं प्रत्ययः अस्य अर्थः अयमस्ति अस्य एवं सर्वम् असत्ये आरोपिते वर्त्मनि मार्गे स्थित्वा तदनन्तरं सत्यं समीहते, तत्र सत्यस्य विज्ञानं कार्यते। एवं रीत्या एव तत्र क्रमः अस्ति कश्चन। क्रमेणैव तादृशं यत् सत्यमस्ति अनारोपितं शुद्धं तस्य विज्ञानं क्रमेणैव भवितुमर्हति। साक्षात् तदेव बोधयितुं नैव शक्यते। अतः उपायाश्चिक्षमाणानां बालानाम् उपलालनात् असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति। वर्त्मनि मार्गे उपलालनाः वञ्चनास्थानापन्नाः मिथ्याभूताः उपायाः सर्वेपि भवन्ति। सर्वेपि उपायाः मिथ्याभूताः। तत्र तात्पर्यं नास्ति। अवगतं वा? कस्य वर्त्मनि, वर्त्मन् शब्दः मार्गः, वर्त्मा मार्गः। एवं अग्रे कस्य क्रमः? उच्यताम्। कथमन्यथा इमो द्विर्वचनम् अडादयश्च स्युः। कथम् अन्यथा इङो द्विर्वचनम् अडादयश्च स्युः? इदानीम् अद्य जीगपत् इत्यादिषु स्थलेषु अडागमः एवं इङ् धातुः अस्ति, तस्य द्विर्वचनं द्वित्वं इदानीं लिटि धातोरनभ्यासस्य इति सूत्रेण द्वित्वं कर्तव्यं। लिटि परतः अनभ्यास धात्वव्यवस्थया इङः इदानीं धातोः अजादेः द्वितीयैकाचः, हलादेः प्रथमैकाचः इत्यादि रीत्या लिटि धातोरनभ्यासस्य इति सूत्रेण धातोः द्वित्वं भवति न वा? तर्हि इन् धातोरपि द्वित्वं वक्तव्यं। तत् कथं स्यात्? तत्र धातुत्वमेव न स्यात्। यदि अर्थवत्वं तत्र न स्यात् तर्हि क्रियावाचकत्वाभावात् तत्र धातुत्वमेव न स्यात्। तर्हि लिटि धातोः इति सूत्रघटक धातुपदेन इङः ग्रहणमेव न स्यात्। तर्हि ग्रहणं न स्यात् चेत् द्वित्वं कथं स्यात्? कथमन्यथा इङो द्विर्वचन अडागम इत्यादयः स्युः। अडागमः इत्यत्रापि तथैव अस्ति। धातोः इति वर्तते, धातोः अडागमः। लिटि तत्र लङ् लुङ् लङ् लुङ् षडुदात्तः धातोः अट् भवति। धातोः तत्रापि सम्बध्यते, तत् कथं स्यात्? अधि
सूत्रेण न आगच्छति तत् अधि इति उपसर्गः अस्ति उपसर्गस्य योगः क्रियते तत् आरोपितम् अस्ति आरोपितम् अर्थवत्वमादायैव तस्य धातुसंज्ञा आरोपितम् अर्थवत्वमादायैव धातुसंज्ञा वास्तवम् अर्थवत्वं तु नास्ति वास्तवम् अर्थवत्वं कुत्रापि नास्ति केवलं वाक्यस्फोटे अन्यत्र कुत्रापि नास्ति हाँ हाँ धातुत्व व्यापकी भूतः भवति कस्याः परिभाषायाः परिभाषायाः प्रवृत्ति कार्यते परिभाषायाः प्रवृत्ति भवति खलु अतः एव सादृश्यं गृह्यते तत्तु शङ्कितं तस्य समाधानमपि वक्ष्यते इदानीम् अनुपतमेव वक्ष्यते अनित्यमस्ति तथा तत् अनित्यत्वे प्रवृत्तिः न भवति इति उच्यते चेत् तथा वक्तुं न शक्यते अनित्यम् इत्यस्य कः अर्थः अग्रे आगच्छति इदानीमेव आगच्छति वक्ष्यामि किं भवतां प्रश्नः आसीत् वा कोऽपि वदतु उच्यताम् कः प्रश्नः आरोपितमेव तदेव स्वीकृत्य तस्य धातुसंज्ञा चलो अग्रे वदतु तथा च प्रत्याहारान्निके अर्थवन्तो वर्णाः इति प्रघट्टके अध्येति अधीते इत्यत्र इकारो अर्थवान् इति भाष्ये स्पष्टमेव उक्तं तत्र कण्ठरवेण उक्तं भाष्यकारैः कुत्र प्रत्याहारान्निके अर्थवन्तो वर्णाः इति प्रघट्टके प्रकरणे अर्थवत् अर्थाः अर्थवन्तः अर्थवन्तः वर्णाः तत्र स्पष्टं किमुक्तम् इकारः अर्थवान् अधीन् इत्यत्र इकारः अर्थवान् इति कण्ठरवेण उक्तं तेन तस्य अर्थवत्वम् अस्ति आरोपितमेव वास्तवं न अर्थवत्वम् अस्ति एवं कन् प्रत्ययोप्यर्थवान् एव स्वार्थकानां प्रकृत्यर्थेन एव अर्थवत्वात् पश्यन्तु एवं कन् प्रत्ययः यः अस्ति अत्यन्त स्वार्थिकः सोऽपि अर्थवान् एव भवति यतोहि तत्र अर्थवत्वं प्रकृत्यर्थेनैव अर्थवत्वं तस्य प्रकृत्यर्थेनैव अर्थवत्वं प्रकृत्यर्थबोधकत्वमेव अस्ति प्रकृत्यर्थबोधकत्वमेव तस्य वर्तते तावता अर्थवत्वम् कल्पना मात्रमिदमिति चेत् न उत्तरोत्तरत्वात् कल्पना मात्रितं भवतां कल्पना अस्ति नाम एतत् सर्वं कल्पना मात्रमस्ति स्वोत्प्रेक्षितं किमपि उच्यते इति चेत् न तथा नास्ति मया स्वोत्प्रेक्षितं नोच्यते एतत् सर्वं कल्पितम् अर्थवत्वम् उपायाश्चिक्षमाणानाम् इत्यादिना उक्तम् अयं सिद्धान्तः वाक्यस्फोटोति निष्कर्षे तिष्ठति इति मतस्थितिः इत्येव सिद्धान्तः अस्माकं वर्तते मम कल्पना नास्ति शास्त्रकारैः उक्तमस्ति उक्तोत्तरत्वात् पदेन वर्णा विद्यन्ते इत्यादिकम् उक्तं खलु एतत् सर्वं हरिकारिका भर्तृहरिभिः एवं शास्त्रकारैः उक्तमस्ति मम उत्प्रेक्षितम् एतत् सर्वं नास्ति कल्पना मात्रम् इति चेत् न उक्तोत्तरत्वात् अवगतं वा कल्पितम् अर्थवत्वम् इति यत् सर्वम् उच्यते भवद्भिः किमपि स्वोत्प्रेक्षितम् उच्यते स्वयं किञ्चित् कल्पयित्वा एतत् सर्वं भवतां कल्पना अस्ति एतत् सर्वम् इति चेत् तथा न कल्पना नास्ति प्रामाणिकम् एतत् सर्वम् अस्ति तत् सर्वम् अर्थवत्वं यत् आरोपितम् एतत् वर्तते तत् सर्वं प्रामाणिकमेव आचार्यैः उक्तोत्तरत्वात् उपायाश्चिक्षमाणानाम् इत्यनेन उत्तरमुक्तम् अस्य
इत्युक्ते नाम तत्र अर्थवत्वम् आरोपितं वर्तते, कल्पितम् अर्थवत्वम् अस्ति। प्रकृतौ प्रत्यये पदेषु सर्वत्र कल्पितम् अर्थवत्वम् अस्ति। अग्रे शास्त्रकृत सम्मता। भाष्यकारैरेव उक्तत्वात्। एतत् शास्त्रकृत सम्मता नैषा कल्पना। नाम अस्माकं शास्त्रे मुनित्रयस्य प्रामाण्यं वर्तते, तत्रापि उत्तरोत्तरं मुनीनां प्रामाण्यं। तर्हि भाष्यादौ एतत् सर्वं नोक्तं, कस्यचित् कारिका भवद्भिः उक्ता, तेन किं प्रमाणं भवति वा? तत् भाष्यकारैः किमपि उक्तं वा, सूत्रकारैः किमपि उक्तं वा, एतत् विषये एतत् शास्त्रकृत सम्मता इयं कल्पना नास्ति इति चेत् न, तथा न। द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्र भाष्ये भाष्यकारैः कंठरवेण किमुक्तं? पूर्णार्थत्वम् उक्तं। कस्य पूर्णार्थत्वं? तत्र कन् इत्यस्य अनित्यस्य अन् प्रत्ययः, अनित्यस्य पूर्णार्थता तत्र भाष्यकारैः उक्ता अस्ति। अवगतं वा? हाँ, किमस्ति? पुनः पंक्ति उच्यतां। द्वितीय तृतीय चतुर्याणि इति सूत्रे पूर्णात् स्वार्थे अनप्रत्ययस्य पूर्णार्थताया भाष्यकारैरेव उक्तत्वात्। नाम प्रकृत्यर्थबोधकत्वं स्वार्थिक प्रत्ययानामपि प्रकृत्यर्थेनैव अर्थवत्वम् इति अस्ति। प्रत्ययानां प्रकृत्यर्थेनैव अर्थवत्वम् इति उक्तं खलु। तर्हि तत्रापि भाष्यं प्रमाणमस्ति। द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्रस्थं भाष्यं। तत्र अन् प्रत्ययः स्वार्थिक प्रत्ययः अस्ति, तस्य पूर्णार्थता भाष्यकारैः उक्ता। अन् प्रत्ययस्य पूर्णार्थता भाष्यकारैः प्रकृत्यर्थम् आदायैव तस्यापि अन् प्रत्ययस्य पूर्णार्थतायाः भाष्यकारैः उक्तत्वात्। एवञ्च प्रत्ययानाम् अर्थवत्वं अत्यन्त स्वार्थिक प्रत्ययानामपि अर्थवत्वम् अस्त्येव। अवगतं वा? अत्यन्त स्वार्थिकानामपि प्रत्ययानाम् अर्थवत्वम् अस्त्येव इत्यत्र भाष्यं प्रमाणम्। अस्मिन् अर्थे भाष्यम् इदं प्रमाणं वर्तते। अग्रे प्रत्ययः इति महासंज्ञा कुर्वतः सूत्रसकृतो अपि सम्मतम् सूत्रकृतो अपि सम्मतम् एव इदम्। प्रत्ययः इति महासंज्ञां कुर्वतः। प्रत्ययः इति महासंज्ञा किमर्थं कृता सूत्रकारैः? ति घु घ इतिवत् किमपि लघुभूतां संज्ञां कृत्वापि निर्वाहः संभवति स्म। तथापि सूत्रकारैः प्रत्ययः इति महासंज्ञा क्रियते। किमर्थं क्रियते? तर्हि भगवता भाष्यकारैः उच्यते, भगवता भाष्यकारेण उच्यते यत् संज्ञा नाम यतो न लघीयः। तो महासंज्ञा क्रियते प्रत्ययः इति महासंज्ञाकरणं किमर्थं? तर्हि उच्यते अन्वर्थत्वाय। महासंज्ञाकरणम् अन्वर्थत्वं नाम किम्? अर्थेन अनुगता अन्वर्था, अर्थेन सह अनुगता संज्ञा या भवति सा एव अन्वर्था संज्ञा इति, अथवा अर्थम अनुगता। अर्थम अर्थेन सह वा अनुगता,
अर्थम अनुगता अथवा अर्थेन सह अनुगता या संज्ञा सा संज्ञा नाम यत्र संज्ञा भवति सा संज्ञा तत्र तस्याः संज्ञा नाम इदानीं किं भवति रूढी शक्तिः स्वीक्रियते सामान्यतः वृद्धिः इति संज्ञा व्याकरणशास्त्रीया संज्ञा संज्ञा नाम किं तत्र रूढी शक्तिः काचित् स्वीक्रियते यया रूढ्या शक्त्या वृद्धि इति पदम् आदैच् रूपम् अर्थं बोधयति अस्मिन् शास्त्रे एव अन्यत्र वृद्धिपदेन आदैच् रूपः अर्थः नैव गृह्यते अस्मिन् शास्त्रे वृद्धिपदम् आदैच् इत्यर्थे शक्तं नाम रूढिशक्तिः अस्ति तत्र रूढिशक्तिः इत्युक्ते अवयवार्थ निरपेक्षा काचित् शक्तिः तत्र वर्तते यथा रथन्तरादि शब्दे तर्हि सामान्यतः तत्र संज्ञा शब्देषु रूढिशक्तिः स्वीक्रियते तत्र अवयवार्थस्य समन्वयः तत्र न भवति किन्तु यत्र महासंज्ञा क्रियते महासंज्ञा यत्र क्रियते तत्र महासंज्ञाकरणेन कः लाभः भवति इति चेत् तत्र अवयवशक्त्या यः अर्थः प्रतीयते तादृश अर्थेन सह सा संज्ञा अनुगता भवति योगार्थेन सह संज्ञायाः अनुगतिः इत्युक्ते यत्र तादृशः अर्थः वर्तते तस्यैव सा संज्ञापि भवति अर्थेन सह सा संज्ञा अनुगता भवति यथा प्रत्ययः प्रत्येति अर्थान् बोधयति इति तस्य तत्र धातुः अस्ति प्रति इति उपसर्गपूर्वकः इण् धातुः अस्ति प्रत्ययः तत्र घञ् प्रत्ययः घञ् एव भवति खलु अच् प्रत्ययः भवति गुणः भवति तत्र प्रति उपसर्गपूर्वक इण् धातोः ज्ञानम् इत्यादि अर्थः प्रत्याययति अथवा प्रत्येति नाम अर्थं बोधयति इत्यर्थः तत्र निजर्थान्तरभावेण तस्य विग्रहः प्रत्याययति इति विग्रहः प्रत्याययति इति प्रत्ययः णिजन्तात् इण् धातोः प्रत्युपसृष्टात् अच् प्रत्ययं कृत्वा प्रत्ययः इति शब्दस्य निष्पत्तिः क्वचित् भवति किन्तु प्रायः अत्र सर्वनाम संज्ञा या वर्तते तत्रापि तथैव सर्वनामस्थान संज्ञा इत्यत्र सत्यं तत्र अवयवार्थ निरपेक्षा एव शक्तिः अस्ति तस्य अन्वर्थत्वं नास्ति कदाचित् तादृश्यः अपि संज्ञाः भवन्ति या संज्ञा प्राचीनैः तत्र व्यवहृता वर्तते ते इत्यादि संज्ञाः अपि सन्ति प्रथमा तत्रापि अन्वर्थत्वं नास्ति प्रातिपदिकसंज्ञा तत्र कथञ्चित् अन्वर्थत्वम् अस्माभिः सम्पादयितुं शक्यते किन्तु सर्वत्र अन्वर्थत्वम् इति नास्ति महासंज्ञायामपि किन्तु प्रायः एवं भवति सर्वनाम संज्ञा अस्ति प्रत्यय संज्ञा अस्ति एतेषां तु अन्वर्थत्वं वर्तते एवञ्च महासंज्ञा प्रत्यय इति महासंज्ञा करणात् इदानीम् अन् कन् इत्यादि अत्यन्त स्वार्थिक प्रत्ययानामपि प्रत्यय इति महासंज्ञा वर्तते तेन तेषामपि अर्थवत्वं वक्तव्यं तेषामपि अर्थवत्वं शास्त्रकारैः अभिमतं वर्तते अतः तेषामपि अर्थवत्वम् अस्ति अवगतं वा सूत्रकाराणामपि अभिमतमस्ति भाष्यकाराणामपि अभिमतं वर्तते सत्यं प्रकृत्यर्थ
स्वप्रकृत्यर्थ स्वप्रकृत्यन्यतरार्थ प्रत्यायकत्वं स्वप्रकृत्यन्यतरार्थ प्रत्यायकत्वं प्रत्ययत्वं। तर्हि स्वप्रकृत्यर्थ प्रत्यायकत्वम् अत्यंत स्वार्थिक प्रत्ययानां वर्तते। येषां तु अर्थः निर्दिष्टः अस्ति, तेषां स्वस्य कश्चन अर्थः अस्ति, स्वार्थप्रत्यायकत्वं तत्र वर्तते। स्वार्थविषयकबोधजनकत्वं तत्र अस्ति। यत्र अर्थनिर्देशः अस्ति तत्र, यत्र नास्ति किं कृत्रिमसंज्ञा एव, कृत्रिमा संज्ञा एव वर्तते। सर्वापि संज्ञा तत्र शास्त्रकारैः या संज्ञा क्रियते सा संज्ञा कृत्रिमा इत्येव उच्यते। क्रियते खलु संकेतः, तत्र तेषु अर्थेषु तस्य शब्दस्य प्रसिद्धिः नास्ति। इदानीम् आ ऐ औ एतेषु अर्थेषु वृद्धिशब्दस्य लोके प्रसिद्धिः नास्ति। शास्त्रकारैः उच्यते आदैच् वृद्धिरादैच्, तर्हि तत्र कृत्रिमा एव संज्ञा। पाणिनीयसंकेतसम्बन्धेन वृद्धिपदम् आदैच् बोधकं भवति। तर्हि अन्यत्र कुत्रापि तदस्ति वा प्रसिद्धं नास्ति। कृत्रिमा इत्युक्ते अनादि संकेतः कश्चन अस्ति चेत् तदानीं सा अकृत्रिमा संज्ञा। किन्तु यत्र केनचित् शास्त्रकारेण स्वकीय शास्त्र प्रक्रिया निर्वाहाय काचित् संज्ञा क्रियते चेत् तत्र तच्छास्त्रकारीय संकेत संबंधेन तस्य सा संज्ञा भवति कृत्रिमा। अग्निः इत्यत्र तत्र तु अकृत्रिमा अग्निः इति अग्निशब्दे सा संज्ञा अस्ति वा अग्निः इति? अर्थबोध कृत्रिम तत्र अनादि यदि संकेतः अस्ति चेत्, शब्दार्थयोः अनादि संकेतः अस्ति चेत् तत्र तस्य अर्थस्य अकृत्रिमा एव संज्ञा इति उच्यते। सः अकृत्रिम बोधकः। कृत्रिमः इत्युक्ते किं भवति? कृत्रिमः इत्युक्ते कृति कार्यं कृतिजन्यं कृत्रिमम् इत्युक्ते। अवगतं वा? यत्र तु अनादिः अस्ति तत्र अकृत्रिमा एव संज्ञा। अनादिः संसर्गः यदि शब्दार्थयोः वर्तते, तत्र घटशब्दस्य कम्बुग्रीवादिमान् अर्थः, तर्हि घटशब्दस्य तत् कम्बुग्रीवादिमतः अर्थस्य संज्ञा वर्तते घट इति। संज्ञा नाम बोधकः शब्दः। संज्ञा इत्युक्ते बोधकशब्दातिरिक्तः न कोऽपि। तर्हि कम्बुग्रीवादिमतः अर्थस्य बोधकः शब्दः अस्ति घट इति। तर्हि इयं घट इति संज्ञा कृत्रिमा संज्ञा वा अकृत्रिमा संज्ञा वा? अकृत्रिमा एव। अकृत्रिमः शब्दः अस्ति तत्र, तद्बोधकः अकृत्रिमः घटशब्दः। तत्र अनादिसंकेतः वर्तते, तत्र केनापि न कृतं। कम्बुग्रीवादिमतः अर्थस्य घट इति संज्ञा केनापि न कृता, अकृत्रिमा एव। भवति तत्र उक्तार्थ। इदानीं तत्तत् प्रत्यय विधायक शास्त्रं वर्तते, तद्बलादेव भवति। अन्यदपि बहु प्रयोजनं भवति तस्य कन् प्रत्ययानाम्। अन्यदपि नित्वम् अस्ति, कुत्रचित् कित्वम् अस्ति, तर्हि प्रयोजनान्तरमपि तस्य वर्तते। यद्यपि अर्थे कोऽपि विशेषः नास्ति, तथापि प्रयोजनान्तरं भवति प्रत्ययानां। टच् अस्ति, तत्र टित्वात् क्वचित् गीप् भवति, एवं रीत्या प्रयोजनान्तरं भवति। तत् शास्त्र नाम प्रत्ययविधान सामर्थ्यात् शास्त्रबलादेव प्रत्ययाः भवन्ति। स्वरगतभेदाः भवन्ति, प्रातिपदिकपदत्वसम्पत्तिः भवति, पदत्वम् अपि सम्पद्यते। तादृशस्य पदस्य
इदानीं प्रत्ययः क्रियते कृत् प्रत्ययः भवति अथवा तद्धित् प्रत्ययः भवति चेत् प्रातिपदिकसंज्ञा अनन्तरं सुबुत्पत्तिः अनन्तरं पदत्वसम्पत्तिः तदानीं खलु प्रयोगार्हता अन्यथा प्रयोगार्हता कथं स्यात् तर्हि प्रयोजनानि बहूनि भवन्ति आर्थिकप्रत्ययः इत्युक्ते अर्थे विशेषः नास्ति तावदेव अर्थे विशेषः नास्ति किन्तु तस्य अन्यत् प्रयोजनं नास्ति इति न अग्रे कस्य अस्ति यदपि औषधेश्च इत्यादि तदपि न अनित्यत्वेपि औत्सर्गिकप्रवृत्त्या इष्टसिद्धेः यदपि औषधेश्च विभक्तौ अप्रथमाय इत्यत्र उक्तं तत्र विभक्तिग्रहणम् अनित्यत्वे ज्ञापकम् अकर्तरिचकारके संज्ञामित्यत्र कारकग्रहणम् अस्य अनित्यत्वे ज्ञापकम् अस्तु अनित्यत्वम् अस्य न्यायस्य अनित्यत्वं स्वीक्रियते तत्र प्रमाणं विभक्तिग्रहणं कारकग्रहणम् इति उक्तं खलु तर्हि किमुच्यते तत्र अनित्यत्वम् अस्तु अनित्यत्वेपि औत्सर्गिकप्रवृत्तिः तु भवति अनित्यत्वं नाम किम् इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः इदमेव अनित्यत्वम् अनित्यत्वं नाम नैव प्रवर्तते इति न अनित्यत्वं नाम यत्र इष्टं तत्र प्रवृत्तिः भवति यत्र नेष्टं यत्र अनिष्टम् अस्ति तत्र प्रवृत्तिः न भवति इदमेव अनित्यत्वम् तर्हि प्रकृते इष्टमस्ति अस्य प्रवृत्तिः इष्टा न्यायस्य अर्थवत् सूत्रे अधातुः इत्यत्र नैव युक्तन्यायस्य प्रवृत्तिः इष्टा अस्ति तर्हि अनिष्टा इष्टा अस्ति इति कृत्वा अत्र प्रवर्तते यत्र नेष्टा तत्र न प्रवर्तते येषाम् इष्टत्वे इत्युक्ते इदानीम् अर्थवत्वस्य लाभः इदानीम् अर्थवत् ग्रहणम् उत्तरार्थं वर्तते तर्हि अनर्थकानां प्रातिपदिकसंज्ञा निवृत्तिः कर्तव्या खलु तर्हि अनर्थकानां प्रातिपदिकसंज्ञा निवृत्तिः कथं भवति तदर्थम् अर्थवत्वस्य लाभः वक्तव्यः तर्हि अर्थवत्वस्य लाभः अस्य न्यायस्य प्रवृत्तौ एव भवति तर्हि अत्र न्यायस्य प्रवृत्तिः इष्टा अत्र न्यायस्य प्रवृत्तिः भवति शास्त्रकाराणामेव नाम शास्त्रकाराणां वै भाष्यकार अन्ततो गत्वा भाष्यकाराणामेव भाष्यकाराणाम् उत्तरोत्तरं मुनीनां प्रामाण्यं स्वीक्रियते तत्र उत्तरोत्तरमुन्यभिप्रेते पूर्वपूर्वमुनीनां तात्पर्यं भवति तर्हि अन्ततो गत्वा भाष्यकाराणामेव प्रामाण्यम् अस्माभिः स्वीक्रियते दृढं प्रामाण्यं तेषां शास्त्रकाराणां सर्वेषां यदि तत्र सम्मतिः अस्ति चेत् इदानीं कश्चित् प्रयोगः शास्त्रकारैः प्रयुज्यते तस्य साधुत्वं प्रतिपादनीयं तर्हि कस्यचित् न्यायस्य अनित्यत्वम् अस्ति तस्य न्यायस्य प्रवृत्तौ एव साधुत्वं यदि उपपद्यते चेत् अनित्यत्वेपि तस्य प्रवृत्तिः तत्र कार्यते इष्टसिद्ध्यर्थम् इष्टं यद् वर्तते तस्य सिद्ध्यर्थं न्यायस्य प्रवृत्तिः यदि अपेक्षिता चेत् तत्र न्यायस्य प्रवृत्तिः भवति यदि न्यायस्य प्रवृत्तौ इष्टं न सिद्ध्यति चेत् न्यायस्य प्रवृत्तिः न भवति अनित्यत्वम् इत्यस्य अयमेव अभिप्रायः इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः इदमेव अनित्यत्वं न तु नित्यं प्रवर्तते सर्वत्र प्रवर्तते इति न प्रवृत्तौ अनित्यत्वमस्ति प्रवृत्तौ अनित्यत्वं न्यायस्य अथवा कस्यचिदपि प्रवृत्तौ अनित्यत्वम् इष्टस्थले प्रवृत्तिः भवति अनिष्टस्थले प्रकृते इष्टमस्ति इष्टस्थले अग्रे औत्सर्गिकप्रवृत्तिः इत्युक्ते स्वाभाविकी प्रवृत्तिः उत्सर्गतः बाधाभावे अनिष्टं किमपि नास्ति नाम इष्टस्थले प्रवृत्तिः भवति तावतैव इष्टस्य सिद्धिः भवति यदि इष्टस्थलेपि प्रवृत्तिः न स्यात् तर्हि न्याय एव निरर्थकः स्यात् अनिष्टस्थलेपि न प्रवर्तते इष्टस्थलेपि न प्रवर्तते तर्हि कुत्र प्रवर्तते कुत्रापि न प्रवर्तेत
इष्टस्थलेऽपि अप्रवृत्तौ न्यायस्य निर्विषयत्वापाताच्च इष्टस्थलेऽपि यदि अग्रे अनित्यत्वज्ञापनस्य कथञ्चित् आवश्यकत्वे अर्थवद्ग्रहणस्यैव ज्ञापकत्वसम्भवाच्च। इदानीम् इष्टस्थलेऽपि अप्रवृत्तौ न्यायस्य निर्विषयत्वापातात् निर्विषयत्वं स्यात्। इष्टस्थलेऽपि यदि अस्य न्यायस्य प्रवृत्तिः न स्यात्, अनिष्टस्थले तु नैव स्यात्, इष्टस्थलेऽपि न स्यात् चेत् कुत्र स्यात्? कुत्रापि अस्य न्यायस्य विषयता न स्यात्, तथा च न्यायस्य निरर्थकत्वं स्यात्। किञ्च किमुक्तम्? अनित्यत्वज्ञापनस्य कथञ्चित् आवश्यकत्वे कथञ्चित् इति शब्दः प्रयुक्तः। तत्र ग्रन्थकारैः कथञ्चित् इत्युक्ते वस्तुतः अनित्यत्वज्ञापनस्य किमपि फलं नास्ति। भाष्यसम्मतं दृढतरं किमपि फलम् अस्य न्यायस्य अनित्यत्वज्ञापने नास्ति। तथापि तुष्यतु दुर्जनन्यायेन कथञ्चित् अनित्यत्वज्ञापनम् अपेक्षितमेव चेत् तर्हि औषधेश्च विभक्तौ अप्रथमायाम् अकर्तरि च कारके संज्ञायाम् इति सूत्रद्वयं यद्वर्तते तत्र विभक्तिग्रहणं कारकग्रहणम् एतद्द्वयम् अस्य न्यायस्य अनित्यत्वे ज्ञापकमिति कथनापेक्षया एतत् अस्मिन् सूत्रे यद् अर्थवद्ग्रहणं वर्तते तदेव अस्य न्यायस्य अनित्यत्वे ज्ञापकं भवतु। इदमेव अर्थवद्ग्रहणम् इह किंचित् त्रपो इति न्यायेन इह किंचित् त्रपो इति न्यायेन एकमेव अर्थवद्ग्रहणम् उत्तरार्थमपि भविष्यति, एवं न्यायस्य अनित्यत्वे ज्ञापकमपि भविष्यति। अवगतं वा? इदम् अर्थवद्ग्रहणम् अत्र सूत्रे क्रियमाणम् अर्थवद्ग्रहणम् एकम् अर्थवद्ग्रहणम् एकमेव अर्थवद्ग्रहणम् उत्तरार्थमपि भविष्यति, एवं न्यायस्य अनित्यत्वे ज्ञापकमपि भविष्यति। भवद्भिः किं क्रियते? सूत्रद्वय घटकं पदद्वयं न्यायस्य अनित्यत्वे ज्ञापकमिति उच्यते। तदपेक्षया लाघवं कुत्र अस्ति? एकम् अर्थवद्ग्रहणम् उत्तरार्थमपि भवति, अस्य न्यायस्य अनित्यत्वे ज्ञापकमपि भवति चेत् लाघवम् अस्ति वा? तत्र द्वयोः ज्ञापकत्व स्वीकारे लाघवम् अस्ति। अर्थवद्ग्रहणं सूत्रकारैः कृतं, तर्हि किमर्थं कृतं? न्यायेन अर्थवत्वस्य लाभः भवितुम् अर्हति खलु। तर्हि अर्थवद्ग्रहणमिदं न्यायस्य अनित्यत्वे ज्ञापकम्। सूत्रकारैः अर्थवद्ग्रहणं कृतं खलु। तर्हि यदि कथञ्चित् न्यायस्य अनित्यत्वं ज्ञापनीयमस्ति चेत् तर्हि अस्यां स्थितौ केन ज्ञापनीयम्? अर्थवद्ग्रहणेन ज्ञापनीयं वा? औषधेश्च विभक्तौ अप्रत्यत्र विभक्तिग्रहणेन कारकग्रहणेन अकर्तरि च कारके इत्यत्र कारकग्रहणेन वा ज्ञापनीयम्? कथं? कुत्र लाघवं? युक्तियुक्तं किं भवति? एकेनैव अर्थवद्ग्रहणेन कार्यद्वयं सिद्ध्यति अस्माकम्। उत्तरार्थमपि भवति, न्यायस्य अनित्यत्वे ज्ञापकमपि भवति। तर्हि लाघवमत्र वर्तते। तत्र द्वयोः ज्ञापकता स्वीकर्तव्या। तदपेक्षया तयोः प्रत्याख्यानमेव अस्तु। तदपेक्षया तयोः प्रत्याख्यानं कृतमस्ति, भाष्यकारैः कृतमपि अस्ति, अतः तस्य प्रत्याख्यानं सम्भवति। अग्रे पूर्वपङ्क्तिः उच्यताम्, अर्थः अनन्तरं वक्ष्यते। बस समाप्त करते थोड़ा सा 10-5 मिनट। अग्रे किमस्ति? उत्तरार्थस्य इह किंचित् त्रपोः इति न्यायेन इह करणस्य सफलत्वोचित्यात् औषधेश्च इत्यादौ विभक्तिकारग्रहणयोर्व्यत्यं सति प्रत्याख्यानसम्भवाच्च इति दिक्। अस्तु, एतावत्पर्यन्तं भवति। इदानीं
उत्तरार्थस्यापि अर्थवद्ग्रहणस्य इह किञ्चित् त्रपो इति न्यायेन अनित्यत्वज्ञापकत्वं स्वीक्रियते। अत्र किञ्चित् एकं प्रयोजनं, यद्यपि उत्तरार्थमस्ति तदा अत्र ग्रहणं किमर्थं कृतं, किञ्चित् प्रयोजनम् अस्ति तस्य, किञ्चिदेव प्रयोजनं, तत् किञ्चित् प्रयोजनं किं, तर्हि अनित्यत्वज्ञापकत्वरूपं इह किञ्चित् त्रपो इति न्यायेन इति उक्तं। तस्य कः अभिप्रायः, तत्र इकोचि विभक्तौ इति सूत्रं वर्तते, श्रुतमस्ति, सूत्रं कः अर्थः तस्य, इकोचि विभक्तौ, इको यणचि इति नोच्यते, इगन्तस्य अजातौ विभक्तौ, उदाहरणं वारिणी, वारीणी इत्यादि। तत्र अचि इति ग्रहणं किमर्थमस्ति, यदि केवलम् उच्यते इगन्तस्य क्लीबस्य नुमागमस्यात् विभक्तौ, तर्हि को दोषः, इगन्तस्य क्लीबस्य नुमागमस्यात् विभक्तौ इति उच्यते चेत् को दोषः, हलादौ विभक्तौ अपि नुमागम प्रसक्तिः भवतु, हलादौ विभक्तौ नुमागम प्रसक्तिः वारिभ्याम् इत्यत्र, वारिभ्याम् इत्यत्र भ्यामि परतः नुमागमः भवतु, तर्हि को दोषः, तर्हि उच्यते तत्र नकारश्रवणापत्तिः स्यात्, तथा न वक्तुं शक्यते, नकारश्रवणापत्तिरिति दोषः वक्तुं न शक्यते, तथा यदि उच्यते चेत् न वक्तुं शक्यते। कुतः, न लोपप्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत्पदं, प्रातिपदिकान्तं यत्पदम् इति वा उच्यतां, प्रातिपदिकसंज्ञकं यत्पदम् इति वा उच्यतां, प्रातिपदिकसंज्ञकं यत्पदं तदन्तस्य नस्य लोपः स्यात्, म्हणजे तत् प्रातिपदिकसंज्ञकमस्ति भ्यामि परतः, तस्य स्वादिष्टसर्वनामस्थाने इत्यनेन पदत्वमपि अस्ति, अस्ति न वा, तर्हि प्रातिपदिकसंज्ञकं पदं जातं वारिन्, तदन्तस्य नस्य लोपः भविष्यति, नकारश्रवणापत्तिस्तु नास्ति, तर्हि अचिग्रहणं किमर्थं, तर्हि उच्यते तत्र कुत्र क्लेशः भवति इति चेत्, तत्र हे वारिन् इत्यत्र हे वारे तत्र प्रयोगः एवं भवति, तत्र सम्बुद्धौ किं स्यात्, सम्बुद्धौ क्लेशः स्यात्, यदि अचि इति नोच्येत तथा सति सम्बुद्धिसंज्ञके प्रत्यये परतः सः हलादि प्रत्ययः, सम्बुद्धिसंज्ञके प्रत्यये वारीसु इति अस्ति, तत्र किं भवति, वारीसु इत्यत्र सु इत्यस्य लोपः भवति, लुक् भवति, स्वमोर् नपुंसकात्, स्वमोर् नपुंसकात् इत्यनेन लुक् भवति, तर्हि वारी इति भवति, इदानीं लुक् भवति, तत्रापि नुमागमः स्यात् इति दोषः, तत्रापि नुमागमः स्यात्, कथं स्यात्, इदानीं वारीसु इत्यवस्थायां तत्र लुकि कृते तदनन्तरं प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सुप्रत्ययम् आदाय हलादि विभक्तौ परतः, इदानीम् अचिग्रहणं सूत्रे नास्ति, इकोचि विभक्तौ इति सूत्रे नास्ति, तर्हि विभक्त्यव्यवहितपूर्वत्वविशिष्टम् इगन्ताङ्गं लभ्यते, तस्य इगन्ताङ्गस्य इदानीं नुमागमः स्यात्, तन्माभूत् इत्येतदर्थं तत्र अचिग्रहणं क्रियते, अवगतं वा, तर्हि तत्र उच्यते तत्रापि भवतु नुमागमः, भवति चेत् पुनः तत्रापि लोपः करिष्यते, न लोपः प्रातिपदिकान्तस्य, तर्हि उच्यते तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवितुं नार्हति, भ्यामादौ तु लोपः भवितुम् अर्हति, किन्तु तत्र लोपः भवितुं नार्हति, कुतः, नगि सम्बुद्ध्योः इति सूत्रमस्ति, सम्बुद्धौ परतः न लोपो न स्यात्, न लोपो निषिध्यते, गौ सम्बुद्धौ च परतः नस्य लोपो न स्यात् इत्येतदर्थकेन नगि सम्बुद्ध्योः इति शास्त्रेण
नलोपस्य निषेधः स्यात् तथा च तत्र नकारश्रवणापत्तिः स्यात्। अवगतम्? तत्र उच्यते यत् कथं तत्र भवद्भिः प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण विभक्तेः लुप्यमान प्रत्ययस्य स्थानिवत् भावं कृत्वा विभक्तिपरकत्वं सम्पाद्य नुमागमः कृतः कथं तद् भवितुमर्हति? यतोहि न लुमताङ्गस्य इति निषेधः अस्ति खलु। लुमता शब्देन लोपः अस्ति न वात्र। स्वमोर् नपुंसकात् इत्यत्र लुक् शब्देन लोपः अस्ति। तर्हि लुमता शब्देन लोपः अस्ति। लुमता शब्देन लुप्ते तन्निमित्तकम् अंगकार्यं न स्यात्। इदम् अंगकार्यमस्ति न वा? इगन्तस्य अंगस्य इति अंगाधिकारे एव वर्तते। यद्यपि तत्र न लुमताङ्गस्य इत्यत्र आङ्गमनाङ्गं वा अंगोद्देश्यककार्यमात्रं गृह्यते। तत्र अंगाधिकारे पठितं वा भवतु अंगाधिकारे पठितं न भवति चेदपि तदपि गृह्यते तत्र। किन्तु इदम् अंगाधिकारीयम् अंगोद्देश्यकं वर्तते कार्यम्। इगन्तस्य अंगस्य नुमागमः। तर्हि अत्र न लुमताङ्गस्य इत्यनेन निषेधः भविष्यति। निषेधः भविष्यति चेत् सुपरकत्वं विभक्तिपरकत्वं हलादि विभक्तिपरकत्वम् अत्र वक्तुं न शक्यते। एवञ्च हलादि विभक्तिपरकत्वाभावादेव तत्र नुमागमस्य प्राप्तिः नास्ति। एवञ्च अचिग्रहणं किमर्थम्? अवगतं वा? अचिग्रहणम् उत्तरार्थम् इति उक्तम्। अचिग्रहणम् उत्तरार्थं वर्तते, तत्र प्रयोजनं नास्ति। तर्हि उत्तरार्थमस्ति चेत् अत्र सूत्रे किमर्थम्? उत्तरसूत्रे एव अचिग्रहणं क्रियताम्। अस्मिन् सूत्रे किमर्थं? तत्र भाष्यकारैः उच्यते उत्तरार्थं यद्यपि उत्तरार्थम् अचिग्रहणं तथापि इह किञ्चित् त्रपो अस्ति। इह किञ्चित् प्रयोजनं हे त्रपो हे त्रपु इति। इत्युक्ते कः अभिप्रायः? अस्मिन् सूत्रे यत् अचिग्रहणं वर्तते तत् अचिग्रहणं न लुमताङ्गस्य इति निषेधस्य अनित्यत्वं ज्ञापयति। किं ज्ञापयति? अनित्यत्वं ज्ञापयति। तर्हि अनित्यत्वं ज्ञापयति चेत् अनित्यत्वे क्वचित् इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः न लुमताङ्गस्य। तेन त्रपु शब्दात् यदा सुप्रत्ययः क्रियते सम्बुद्धौ सुप्रत्ययः क्रियते तदानीं किं भवति? न लुमताङ्गस्य इति निषेधः भवति। न लुमताङ्गस्य इति निषेधः भवति। नाम नुमागमे कर्तव्ये न लुमताङ्गस्य इत्यनेन निषेधः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य निषेधः भवति चेत् तत्र विभक्तिपरकत्वाभावात् नुमागमः न भवति। अवगतं वा? नुमागमः न भवति चेत् त्रपु इत्येव रूपम्। ह्रस्वस्य गुणः इत्यनेन गुणे कर्तव्ये न लुमताङ्गस्य इत्यस्य सम्बुद्धौ ह्रस्वस्य गुणः क्रियते खलु। तर्हि ह्रस्वस्य गुणः इत्येव सूत्रमस्ति। ह्रस्वस्य गुणः इत्यनेन गुणे कर्तव्ये तत्र किं भवति? न लुमताङ्गस्य इति निषेधः न प्रवर्तते इति कृत्वा सम्बुद्धिनिमित्तकः गुणः भवति। तथा च त्रपो इत्यपि रूपं सिद्ध्यति। तर्हि हे त्रपो हे त्रपु इति रूपद्वयं सिद्ध्यति। अवगतं वा? अयमेव हे इह किञ्चित् त्रपो इति न्यायः। नाम उत्तरार्थस्यापि अत्र किञ्चित् प्रयोजनम् अस्ति। सर्वथा निष्प्रयोजनं नास्ति। अस्मिन् सूत्रे अचिग्रहणं कृतं तस्य किञ्चित् प्रयोजनमस्ति। तच्च किञ्चित् प्रयोजनं किं? न लुमताङ्गस्य इत्यस्य अनित्यत्व ज्ञापनम्। अत्र ग्रहणस्य इकोचि विभक्तौ इति सूत्रे अचिग्रहणस्य प्रयोजनमस्ति। तेन हे त्रपो इति रूपस्य सिद्धिः, हे त्रपु इति रूपस्यापि सिद्धिः। सम्बुद्धौ रूपद्वयं हे वारे हे वारि इति रूपद्वयं सिद्ध्यति।
तद्वत् अत्रापि अर्थवत् ग्रहणम् उत्तरार्थमपि इह किञ्चित् त्रपो इति न्यायेन अस्य न्यायस्य अनित्यत्वे ज्ञापकमपि भवतु। यदि न्यायस्य कथञ्चित् अनित्यत्वं ज्ञापनीयमेव इत्याग्रहः तर्हि अस्य न्यायस्य अनित्यत्वे ज्ञापकं भवतु। इति दिक् अत्र किञ्चित् विरामः क्रियते 5 निमेषाः 10 निमेषाः तदनन्तरं पुनः